हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा इदं लक्ष्म्यै इदं मम ॐ तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहं स्वाहा इदं लक्ष्म्यै इदं मम ॐ अश्वपूर्णां व्रतमद्यां हस्तिनादा प्रमोदिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी द्विषतां स्वाहा इदं लक्ष्म्यै इदं मम ॐ अश्वस्मितां हिरण्यप्राकारमात्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं स्वाहा इदं लक्ष्म्यै इदं मम ॐ चन्द्रां प्रभासां विशसा ज्वलन्तीं श्रियं लोके देवदुष्टमुदारां तां पद्मनेमिं शरणं महः प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणोमि स्वाहा इदं लक्ष्म्यै इदं मम ॐ आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तु मां